युद्धपरिश्रान्तं समरे चिन्तया श्रुतम्। रावणं शक्रद्रो दृष्ट्वा युद्धाय समुपस्थितम्। दैवतैस्य समागम्य दृष्टुमप्यकतोरणम्। उपागम्य पवित्रामं मकस्यो भगवान् ऋषिः। राम राम महापाको शृणु गुह्यं सनातनम्। येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपे नित्यम् अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्तासोहप्रशमनं आयुर्वर्धनमुत्तमम्। लक्ष्मीमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्महूत्केशः तेजस्वी लक्ष्मीपावनः। एष देवासुरहनान् लोकान् पाति कपस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः। महेन्द्रो धनदकालो यमः सोमो यमापतिः। पितरो वसवसात्या यश्विनौ मरुतो मनुः। वायुर्वह्निप्रजा प्राणः ऋतुकर्ता प्रभाकरः। आदित्यसविता सूर्यः ककभूषा कपस्तिमान्। सुवर्णशत्रुस्सो भानुः हिरण्यरेतो दिवाकरः। हरिदस्वः सहस्राक्षिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनशम्भुस्त्वष्टामार्ताण्डांशुमान्। हिरण्यगर्भः शिशिरहस्तपनो भास्करो रविः। अग्निगर्भो अतिते पुत्रः सङ्गः शिशिरनाशनः। व्योमनादस्तमोपेति रुक्यजुस्सामपारकः। कनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्कमः। आदपि मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रहरताराणामधिपो विश्वपावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। पूर्वाय किरये पश्चिमायात्रये नमः। ज्योतिर्घनाम्नां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रभूताय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युते सार्य सूर्याय आदित्यवस्यसे। पार्श्वतेः सर्वपक्ष्याय रौद्राय वभुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। दशामीकरापाय वह्नये विश्वकर्मणे। नमस्तमो अभिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तथैव सृजति प्रभुः। पायत्येष तपत्येष वर्ष्यत्येष कपस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च फलं सैवाग्निहोत्रिणां। वेदात् स कृतवत्सैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। येन मापत्सु कृत्रेषु गान्धारेषु भयेषु च। कीर्तयं पुरुषः कश्चिं नावसीतति राघव। जयश्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि। अस्मिञ्चने महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्वा तथागस्यो जगाम स यथा कथम्। एतच्छ्रुत्वा महातेजा नष्टः शोको अभवत् तथा। तारयामास सुप्रीतो राघवप्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वात् परं हर्षमवाप्तवान्। त्रिरासम्यस्तुतिर्भूत्वा धनुराधार्य वीर्यवान्। रावणं प्रेक्ष्य कृष्टात्मा युद्धाय समुपागमत्। सर्वयत्येन महता वधे तस्य धृतोऽभवत्। अधर्विरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रकृष्यमाणः। निशिशरपति संशयं विदित्वा सुरहनमद्य गतो वसस्वरेति।